नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं चिन्तनं तु षष्ठीतत्पुरुषसमासस्य विषये आसीत्। तत्र यानि निषेधकसूत्राणि सन्ति तानि सर्वाणि अस्माभिः अधीतानि। तत्र तु त्रिजकाभ्यां कर्तरि इति सूत्रम् आदौ अधीतं, यत्र त्रिच् प्रत्ययान्तशब्दः नूल् प्रत्ययान्तशब्दः कर्त्रार्थे वर्तते, तदानीं कर्मणः षष्ठी भवति। कृद्योगे कर्मणः षष्ठी भवति। तादृशषष्ट्यन्तपदस्य त्रिजन्तपदेन अकन्तपदेन सह समासः न भवति इति उक्तं। तस्य प्रतिप्रसवः अस्ति याजकादिभिश्च इति सूत्रेण। याजकादिगणे पठितानां शब्दानां यद्यपि ते शब्दाः त्रिजन्ताः अकन्ताः सन्ति, तथापि तेषां विषये तु षष्ठीतत्पुरुषसमासः भवति। त्रिजकाभ्यां कर्तरि इति सूत्रस्य निषेधकसूत्रमस्ति याजकादिभिश्च इति सूत्रं। तत्पश्चात् न निर्धारणे इति सूत्रमपि पठितं। निर्धारणार्थे षष्ठीविभक्तिः भवति। यतश्च निर्धारणम् इति सूत्रेण षष्ठीविभक्तेः विधानं भवति। यदा समुदायात् एकदेशस्य पृथक्करणं भवति, जातिगुणक्रियासंज्ञाभिः एकदेशस्य पृथक्करणम्, अपि च कञ्चन धर्मम् आधारीकृत्य, तदानीं तत्र किं समुदायस्य षष्ठीविभक्तिः अथवा सप्तमीविभक्तिः भवति निर्धारणार्थे। तादृशषष्ट्यन्तपदस्य समासः न भवति इत्यपि अस्माभिः दृष्टं, न निर्धारणे इति सूत्रं। तदनन्तरं पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति सूत्रेण यत्र पूर्णप्रत्ययान्तशब्दाः सन्ति, षष्ट्यन्तपदस्य पूर्णप्रत्ययान्तशब्देन सह समासः न भवति। यथा छात्राणां पञ्चमः, छात्राणां दशमः इत्यादि उदाहरणानि। अपि च सत्संज्ञकशब्दः शत्रुशानेस् प्रत्ययान्तशब्दः षष्ट्यन्तपदस्य शत्रन्तस्य शानजञ्च अन्तेन सह समासः न भवति इति उक्तं। तत्र केवलम् एकमेव उदाहरणं सम्भवति। द्विषन् इति विषये, द्विषन् इति शब्दस्य विषये एव समासः निश्चितः अस्ति। यतोहि तत्र सत्प्रत्ययान्तशब्देन सह षष्ठीविभक्तिः एव न प्राप्यते। शत्रान्तपदम् अथवा पदम् अस्ति चेत् कर्मणः षष्ठीविभक्तिः न भवति, तत्र द्वितीयविभक्तिः एव भवति। अतः षष्ठी एव न प्राप्यते। केवलम् एकस्य शब्दस्य विषये एव इदं सूत्रं प्रवर्तते। अनन्तरं गुणवाचकशब्दः अस्ति चेदपि षष्ट्यन्तपदस्य समासः न भवति। तत्तु गुणवाचकस्य विषये अस्माभिः उक्तम्, अनित्यम्, अयं निषेधः अनित्यः सर्वत्र प्रवर्तते इति नास्ति। एवं षष्ट्यन्तपदस्य तृप्तिवाचकशब्देन सह अपि समासः निषिद्धः अस्ति। फलानां तृप्तः इति। एवं कृद् अव्ययं यदस्ति तेन सह अपि समासः निषिद्धः अस्ति। अपि च तव्यप्रत्ययान्तशब्देन सह समासः निषिद्धः। अनन्तरं समानाधिकरणवाचिशब्देन सह समासः निषिद्धः इति तत् सर्वम् अस्माभिः दृष्टम्। इदानीं ततः अग्रे तेन च पूजायाम् इति सूत्रमपि अस्माभिः दृष्टं। तप्रत्ययान्तशब्दः सामान्यतया कर्मार्थे भवति अथवा भावार्थे भवति, भूतकालार्थे भवति, परन्तु कदाचित् वर्तमानकालार्थे अपि तप्रत्ययः भवति। मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रेण तप्रत्ययः वर्तमानकालार्थे भवति। तत्र इच्छार्थकशब्दः मति इति शब्दः, बुद्ध्यर्थकः, अनन्तरं पूजार्थकः, एतेभ्यः तप्रत्ययः कर्मार्थे भावार्थे विधीयते, परन्तु वर्तमानकालार्थे विधीयते। तर्हि तप्रत्ययस्य योगे तु कर्तुः, यदि कर्मार्थे तप्रत्ययः विहितः तर्हि कर्तुः षष्ठीविभक्तिः न भवति, कर्तुः तृतीयाविभक्तिः एव भवति। तर्हि अत्र तेन च पूजायाम् इति सूत्रस्य का गतिः, कथं षष्ठी लभ्यते इति प्रश्नः भवति। तदर्थम् अस्माभिः उक्तं, तस्य च वर्तमाने इति सूत्रेण वर्तमानकालतप्रत्ययः अस्ति चेत् कर्तुः षष्ठीविभक्तिः भवति, तस्य च वर्तमाने इति सूत्रेण इति कृत्वा तादृशषष्ट्यन्तपदस्य वर्तमानकालार्थे विहितः यः तप्रत्ययः तेन सह समासः निषिद्धः अस्ति। यथा राज्ञां मतः इति, राज्ञां बुद्धः
राज्ञां बुद्धः राज्ञां पूजितः इत्यादीनि उदाहरणानि एतदपि अस्माभिः चर्चितम्। इदानीं तत्र अधिकरणवाचिना च इति सूत्रम् अस्माभिः आरब्धमासीत्। तत्र एव तत्र अस्माभिः तत्र तिस्रः परिभाषाः दृष्टाः खलु। अनन्तरस्य विधि वा प्रतिषेधः वा, अनन्तरं मध्ये अपवादः पूर्वान् विधीन् बाधन्तेनोत्तरान्, अनन्तरं तत्र पुरस्ताद् अपवादः अनन्तरान् विधीन् बाधन्तेनोत्तरान् इति तिस्रः परिभाषाः अस्माभिः अधीताः। तर्हि तत्र प्रसङ्गप्राप्तः इति कृत्वा तस्य विषये चिन्तनम् अस्माभिः कृतं। किमर्थं प्रसङ्गप्राप्तम् इति चेत् अधिकरणवाचिना च इति सूत्रस्य विषये एतासां परिभाषाणां प्रयोगः इत्युक्ते वस्तुतः परिभाषाद्वयस्य प्रयोगः शक्यते इति कृत्वा परिभाषाणां चिन्तनमपि अस्माभिः कृतम्। इदानीम् अधिकरणवाचिना च इति सूत्रम् एकवारं पठित्वा इतोपि अग्रे सूत्रद्वयमत्रयम् अस्ति, तद् दृष्ट्वा अस्माभिः कर्मधारयसमासः इति विषयः आरप्स्यते। अस्तु, तर्हि अधिकरणवाचिना च इति सरलभगिनी आरब्धुमिच्छति वा? अधिकरणवाचिना च अधिकरणार्थे विहितप्रत्ययः तदन्तेन सुबन्तेन षष्ठ्यन्तं समर्थं सुबन्तं न समस्यते। अधिकरणार्थे तो अधिकरणे च द्रव्यगति प्रत्यवसानार्थेभ्य इति सूत्रेण क्तप्रत्ययः विधीयते। तादृशस्य क्तप्रत्ययान्तस्य एव अधिकरणवाचिना इति शब्दस्य द्वारा ग्रहणं भवति। अधिकरणवक्ति इति अधिकरणवाची, तेन अधिकरणवाचिना तृतीयान्तश्च अव्ययम्। सुबामन्त्रिते पराङ्गवतस्वरे इत्यस्मात् सूत्रात् सुप् इत्यस्य अनुवृत्तिः भवति। प्राक्करारात् समास इत्यस्मात् सूत्रात् समास इत्यस्य अधिकारः। सः सुपा इत्यस्य अधिकारः। षष्ठी इत्यस्मात् सूत्रात् षष्ठी इत्यस्य अनुवृत्तिः। न निर्धारणे इत्यस्मात् सूत्रात् न इत्यस्य अनुवृत्तिः। तेन च पूजायाम् इत्यस्मात् सूत्रात् तेन इत्यस्य अनुवृत्तिः। तत्पुरुष इत्यस्य अधिकारः। अनुवृत्तिसहितसूत्रं षष्ठी सुप् अधिकरणवाचिना तेन सुपास न तत्पुरुष समास च। अधिकरणवाचिना च इति सूत्रेण षष्ठी तत्पुरुष समास च निषेधसूत्रमस्ति। तत्र षष्ठी तत्पुरुष समासः न सम्यस्यते। अधिकरणार्थविहितक्तप्रत्यय तदन्तेन सुबन्तेन स षष्ठ्यन्तं सुबन्तं न सम्यस्यते इति अर्थः। तो अधिकरणे द्रव्यगति प्रत्यवसानार्थेभ्य इति सूत्रेण वयं जानीमः न लोका इति सूत्रेण अहं न स्मरामि, तेन प्रत्ययस्य षष्ठी विभक्ति न प्रत्ययोगे षष्ठी विभक्ति न भवति, किन्तु इति सूत्रेण तो अधिकरणे च द्रव्यगति प्रत्यवसानार्थेभ्य इति सूत्रेण च प्रत्ययस्य विधानं भवति। तो प्रत्यान्तस्य एव अधिकरणवाचिना शब्दद्वारा ग्रहणं भवति अनेन सूत्रेण। तो अधिकरण यदि अस्ति तत्र अधिकरण इति अधिकरणवाची शब्द इति यदि अस्ति तत् अनेन सह षष्ठी यदि सुबन्तं पदम् अस्ति तस्य न भवति षष्ठी समासः। आं समीचीनं भगिनि, सम्यक्। तर्हि तत्र अग्रे तत्र सूत्रमस्ति द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रं, तदपि एकवारं सम्पूर्णतया पठनस्य आवश्यकता नास्ति, केवलं वाक्यद्वयम् अनन्तरं बाधवृत्तिसहितसूत्रम्। अस्तु। तौ अधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रेण अधिकरणार्थे तप्रत्ययः विहितः, तर्हि एकस्मिन् वाक्ये कर्तृकर्मणो द्वे अपि अनुक्ते भवितुम् अर्हति। एवं यत् अधिकरणवाचिनश्च इति सूत्रेण अधिकरणवाचिनस्तस्य प्रत्योगः अनुक्तकर्तुं षष्ठी विभक्ति या वा न चेत् अनुक्तकर्मणः भवति। न भगिनी क्षम्यतां, तत्र सूत्रं पठतु, अग्रे अस्ति। अग्रे तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रं प्रदर्शितं खलु। अस्तु।
तो अधिकरणे च द्रव्यगतिप्रत्ययनार्थेभ्यः द्रव्यगतिप्रत्यवसनार्थेभ्यः यत् विहित स अधिकरणे भवति। द्रव्य अर्थेभ्यः वाचकेभ्यः गत्यर्थकेभ्यः प्रत्यवसनार्थेभ्यः भोजनार्थकेभ्यः च धातुभ्यः अधिकरण अर्थिक प्रत्यय विधीयते च अनुवृत्ति साधनं तदनन्तरं अनुवृत्ति आमाम् अनुवृत्ति पठतु। तो अनुवृत्ति अस्ति अधिकरणे द्रव्य गति प्रत्यवसनार्थेभ्यः कृत कृतच्च। तो द्रव्य इति ये त्रय भागाः सन्ति इति सूत्रे द्रव्य इति भवति अधिकरणं यथा घट भूतलवत् भवति तो भूतलम् इति अधिकरणम् अस्ति। तो इति स्थानं द्रव्यम् इत्युक्ते स्थैर्यम् इति अर्थः स्थिरता। इति स्थैर्यं भूतल स्थैर्यम् अस्ति साधु। यत् आश्रित यस्मिन् आश्रितं भवति तत् भवति अधिकरणं साधु। इति स्थैर्यम् द्रव्यं गत्यार्थकपदानि वयं जानीमः गम् व्रज इति। प्रत्यवसानार्थे मीन्स् भोजनार्थे ये धातवः सन्ति तेषां कृत् प्रत्ययः च इति योजितं भवति अनेन। यथा गत् इति भवति स्थितं भवति तिष्ठ यदि स्था भवति चेत् स्थितं भवितुं शक्नोति। प्रत्यवसानस्य यत् भुज अस्ति तत् भुक्त इति भवति इति। इत्युक्ते भवती तत्र भूमिः इति अस्मिन् अर्थे इत्युक्ते तथा नास्ति, तत्र धातोः उल्लेखः अस्ति। तादृशधातुः यः धातुः स्थिरतां बोधयति तादृशधातुः अथवा गत्यर्थकता स्था इति उदाहरणम् समीचीनं। स्था इति उदाहरणं गत्यर्थकधातवः प्रत्ययभोजनार्थकधातवः। इत्युक्ते सामान्यतया तप्रत्ययः कर्मार्थे भवति अथवा भावार्थे भवति। अस्मिन् सूत्र इति आधारेण अपि स्थिरधातव वा गत्यार्थकप्रत्ययनासनार्थे प्रत्यय योजनं कर्तुं शक्नुमः। न तावदेव न। इत्युक्ते तत्र इत्युक्ते सर्वेभ्यः धातुभ्यः तप्रत्ययः कर्मार्थे अथवा भावार्थे भवति खलु। एतेभ्यः धातुभ्यः तप्रत्ययः अधिकरणार्थे भवति इति अधिकरणार्थे भवति। कर्तरक यदि एकसूत्रमस्ति तद् गत्यार्थक श्लिङ् श्लिङ् कर्मक अनेन कर्तरार्थके भवति। अत्र एते धातवः अधिकरण अर्थे भवन्ति। अधिकरणार्थे तप्रत्ययः भवति। अत्र सूत्रे चकारग्रहणं किमर्थं कृतम् इति चेत् एतेभ्यः धातुभ्यः केवलम् अधिकरणार्थे एव तप्रत्ययः भवति इति नास्ति। कर्मार्थे भावार्थे अपि यथा प्राप्तं तदपि भवति, अधिकरणार्थे अपि भवति। इत्युक्ते कर्मार्थे भावार्थे इति प्रबाद्य अधिकरणार्थे भवति इति नास्ति। अधिकरणार्थे अपि भवितुमर्हति, कर्मार्थे भावार्थे इति अपि भवितुमर्हति, कर्त्रार्थे अपि भवितुमर्हति। यत्र प्रसक्तं कर्त्रार्थे अपि भवितुमर्हति। गत्यर्थकधातुभ्यः द्रव्यार्थकधातुभ्यः कर्त्रार्थे अपि भवति। अस्तु इति अत्र विशेषः अस्ति। अत्र अधिकरणार्थे इत्यस्य अर्थः कः? अधिकरणार्थे प्रत्ययः भवति इत्यस्य अर्थः कः? उदाहरणं इदं यातं रमापते इति यत्र अस्ति। तो यातम् इति यत् इति भगिनी अहं न पठितवती। अस्तु, इदानीम् उदाहरणस्य परिशीलनात् पूर्वम् अत्र तप्रत्ययस्य योगे कर्तुः कर्मणः का विभक्तिः भवति इति वदतु एकवारम्।
कर्तुः कर्मणस्य प्रत्ययस्य योगे षष्ठी विभक्ति कर्तृकर्मणो कृति अनेन भवितुं शक्नोति, किन्तु न लोका अनेन तस्मात् पूर्वं तप्रत्ययः इदानीं अधिकरणार्थे विहितः चेत् प्रथमतया किं वक्तव्यं तत्र? पुनः पृच्छतु भगिनि। तप्रत्ययः अधिकरणार्थे विहितः चेत् तत्र किं वक्तव्यम्? आदौ कर्तृकर्मणो कृति इति सर्वं चिन्तनात् प्राक् किं वक्तव्यम्? अधिकरणम् उक्तमस्ति। अधिकरणम् उक्तं भवति। उक्तं चेत् तस्य का विभक्तिः? प्रथमा विभक्तिः। अस्तु, तर्हि प्रथमतया प्रत्ययः अधिकरणार्थे विहितः चेत् अधिकरणम् उक्तम् अस्ति। अधिकरणम् उक्तम् अस्ति चेत् कर्तुः का गतिः, कर्मणः का गतिः? अनुक्तं भवति। द्वयमपि अनुक्तं भवति। इदानीं विभक्तिचिन्तनं करोतु। वदतु, भवती आरब्धवती। इदं यातं रमापते अनेन इदम् इति यत् अस्मिन् तस्मात् पूर्वम् उदाहरणात् पूर्वं कर्तुः का गतिः, कर्मणः का गतिः, का विभक्तिः भवति कर्तुः कर्मणः च? कर्तुः तृतीया भवति, कर्मस्य द्वितीया आगच्छति। साधु प्रतिपाद्यते किञ्चित्। अस्तु, तत्र मेहुल् महोदय किञ्चित् साहाय्यं करोतु पुनस्मरणार्थम्। अहं मन्ये तत्र कर्तृकर्मणो कृति इत्यनेन कर्तुः अथवा कर्मणस्य षष्ठी विभक्तिः भवति कृत्योगे। कृत्योगे कर्तुः कर्मणः षष्ठी विभक्तिः भवितुम् अर्हति। अस्तु, सत्यम्। अनन्तरं यदा वाक्ये कर्तुः अपि च कर्म द्वयमपि प्राप्तमस्ति चेत् तत्र उभयप्राप्तिः अस्ति। अतः कर्तुः एव विस्मृतवान्, परन्तु कर्तुः कर्मणः एव षष्ठी भवति। कर्म एव षष्ठी भवति, न तु कर्तुः। कर्तुः तु विकल्पेन वार्तिकेन भवितुम् अर्हति षष्ठी विभक्तिः। सत्यं। तर्हि इदानीं तत्तु सामान्यव्यवहारः अस्ति। अत्र तप्रत्ययस्य विषये इतोपि विशेषः अस्ति खलु? अस्तु, वंशी भगिनी वदतु। तत्र निषेधः भवति। तत्र सम्पूर्णसूत्रं वदतु, यतोहि यद् पदम् आवश्यकं तत् न उक्तवती। अस्तु, एकनिमिषं वदतु। दीर्घं सूत्रमस्ति किल, नालोक एकनिमिषः वदामि। न लोकाव्यय निष्ठा कलतॄणाम् इति अस्ति सूत्रं। निष्ठा प्रत्ययः अस्ति। क इति निष्ठा तत्तवतु निष्ठा इति निष्ठासंज्ञकः प्राप्नोति इति कारणात् तत्र निष्ठा यदि तप्रत्ययस्य अधिकरणार्थे अस्ति तस्मात् अधिकरणं प्रथमा विभक्ति प्राप्नोति। कर्तुः कर्मणः अनुक्तः अस्ति इति कारणात् तत्र कर्तुः कर्मणः अनुक्तः कर्तुः कर्मणः षष्ठी विभक्ति प्राप्नोति। उभयप्राप्तौ कर्मणि, यतोहि तत्र उभयप्राप्तौ कर्मणि इति सूत्रेण तत्र कर्मणः एव षष्ठी प्राप्नोति, परन्तु तस्यापि निषेधः भवति। नालोकाव्ययनिष्ठा कलतॄणाम् इति सूत्रेण तत्र कर्मणः अपि षष्ठी विभक्ति न प्राप्नोति। कर्तुः कर्मणः वा द्वयोः षष्ठी विभक्तिः न भवति, निषेधः अस्ति। कलतॄणाम् इति सूत्रेण कर्तुः कर्मणः द्वयोः अपि षष्ठी विभक्तिः न भवति, निषिद्धः इति कृत्वा। तर्हि इदानीम् अधिकरणार्थे तप्रत्ययः विहितः चेत् अधिकरणस्य प्रथमा विभक्तिः कर्तुः कर्मणः च षष्ठी विभक्तिः न भवति इति तु एव एतावता प्राप्तं। तर्हि इदानीं यदि वाक्ये केवलं कर्ता एव अस्ति, कर्म नास्ति इति चिन्तयतु। यदि वाक्ये केवलं कर्ता एव अस्ति तर्हि तदानीं कर्तृकर्मणो कृति इति सूत्रेण कर्तुः अनुक्तः अस्ति इति कारणात् कर्तुः षष्ठी विभक्ति प्राप्नोति, परन्तु तस्यापि निषेधः भवति। यतोहि तप्रत्यययोगेन न लोकाव्ययनिष्ठा
तृणाम् इति सूत्रेण तप्रत्ययोगे षष्ठीविभक्ति कदापि न भवति इति कारणात् तत्रापि षष्ठीविभक्ति न भवति। तर्हि किं भवति? तत्र तु तृतीयविभक्ति एव भवति। तत्र यदि तत्र षष्ठीविभक्ति न भवति कर्तृकरणयोः तृतीया इति सूत्रेण तत्र तृतीयविभक्ति एव प्राप्नोति। तर्हि तृतीयविभक्तिः एव भवति चेत् तर्हि किमर्थं समाससूत्रं षष्ठीविभक्तेः सम्बद्धसूत्रं? तृतीयविभक्ति प्राप्नोति चेत् किमर्थं तत्र अधिकरणवाचिना च इति सूत्रं भगिनी पठितवती खलु? किमर्थं तादृशसूत्रं षष्ठीविभक्तिः एव न प्राप्ता चेत्? कुत्रचित् तत्र अधिकरणवाचिनश्च इति सूत्रेण तत्र षष्ठीविभक्ति प्राप्नोति। किं तत्र अधिकरणं षष्ठीविभक्ति प्राप्नोति इति कारणात् तत्र समासः न भवति। अधिकरणार्थे यदि प्रत्यय अधिकरणार्थे प्रत्ययः लिखितः चेत् तत्र अधिकरणवाचिनश्च इति सूत्रमपि पठतु भवति। हा पठामि भगिनि। केवलं प्रथमवाक्यस्य अनुवृत्तिः। अधिकरणवाचिनश्च इति सूत्रमस्ति। अधिकरणवाचिनः तस्य प्रयोगे षष्ठीविभक्ति भवति। तत्र उदाहरणमस्ति इदम् एषाम् आसितम्। आसितं न सूत्रम् अन्ततो गत्वा सूत्रमस्ति खलु तत् पठतु। सर्वं पठामि वा भगिनि? न अन्तके उदाहरणं नास्ति तत्र भवती अन्यत्र पश्यन्ती अस्ति। भवत्याः स्क्रीन् एव पश्यन्ती अस्मि। तत्र अधिकरणवाचिनस्य सूत्रं अधिकरणवाचिनः तस्य प्रयोगे षष्ठीविभक्ति भवति। तो अधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रेण अधिकरणार्थे यः तप्रत्ययः विद्यते तस्य ग्रहणं भवति प्रकृतसूत्रे। तप्रत्ययः निष्ठासंज्ञकः इति कृत्वा तस्य योगे कर्तुः कर्मणः च षष्ठी न भवति। न लोकाव्ययनिष्ठाफलतृतॄणाम् इति सूत्रेण प्रकृतसूत्रं न लोकाव्ययनिष्ठाफलतृतॄणाम् इति सूत्रस्य अपवादः अस्ति। अधिकरणं वक्ति इति अधिकरणवाची तस्य अधिकरणवाचिनः षष्ट्यन्तं च अव्ययं षष्ठी शेषे इत्यस्मात् षष्ठी इत्यस्य अनुवृत्तिः तस्य च वर्तमाने इति सूत्रात् तस्य इत्यस्य अनुवृत्तिः अनभिहिते इत्यस्य अधिकारः अनुवृत्तिसहितसूत्रम् अधिकरणवाचिनः तस्य च षष्ठी अनभिहिते यथा इदम् एषाम् आसितम् इदम् एषां शयितम् इदम् अहेः सुप्तम् इदं वनकपेः यातम् इदम् एषां भुक्तम् इदम् एषाम् आशितम् इदम् एषाम् अशितम् इदम् एषां गतम्। अत्र तु अधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रेण तत्र अस्ति स्थानार्थे अस्ति इति चिन्त्यं। द्रव्य इत्युक्ते तत्र स्थित इति किमपि अस्ति न भगिनि? तत्र स्थैर्यवाचकः अस्तु क्षम्यतां। स्थैर्यवाचकशब्दः अस्ति। गति अपि अस्ति। तत्र तु यातम् इति गति अस्ति। भुक्तम् इति प्रत्यवसानार्थे अस्ति। अशितम् इति प्रत्यवसानार्थे। एतेषां शब्दैः सह यदि तत्र तप्रत्ययः अधिकरणार्थे अस्ति तत्र अधिकरणशब्दः यः अस्ति तस्य षष्ठीविभक्ति भवति अधिकरणवाचिनश्च इति सूत्रेण। यदा षष्ठीविभक्ति प्राप्नोति तदा तत्र समासः भवति वा इति प्रश्ने सति तत्र अधिकरणवाचिना च इति सूत्रेण तत्र तस्य निषेधः भवति। अतः तत्र किमर्थम् इदं सूत्रम् इत्युक्ते तत्र षष्ठीविभक्ति अधिकरणशब्दः यः अस्ति तत्र वाक्ये तत् षष्ठीविभक्ति प्राप्नोति तस्य यदि षष्ठीविभक्ति भवति तत्र समासः अधिकरणवाचिना च इति सूत्रेण तत्र तस्य निषेधः भवति। अतः तत्र इदम् एषां शयितम् इत्यस्मिन् शयितम् इति तु तत्र स्थैर्यवाचकशब्दः अस्ति। अतः एषाम् इति तु
शयितं षष्ठी विभक्ति शयितम् इति स्थैर्यवाचकम् इति वा? आम्, शयितम् इति तत्र तत्रैव स्थैर्यवाचकम्। एषाम् इति तु तत्र तु अधिकरणशब्दे एषु एषु शयितम् इति सामान्यवाक्यं भवति। यदि तत्र लटिवाक्यं किम् अस्ति? लटिवाक्यं किम् अस्ति? वदामि, तत् एषु नास्ति, तत्र एतस्मिन् भवति, एषाम् वाक्ये किं किम् अस्ति? कर्ता अस्ति वा, कर्म अस्ति वा, अधिकरणमस्ति वा, किं किम् अस्ति? इदम् इति तु इदं तु कर्ता अस्ति, इदं तु कर्ता अस्ति। एषाम् इति तु एकनिमिषं भगिनि, एषां तु अत्र तु अधिकरणवाचिनः शब्दः अस्ति। एषाम् इति तु प्रथमा विभक्ति भवेत्, अतः तत्र न अत्र शयितम् इत्यत्र इदं शयितम् इति अस्ति खलु? सत्यं क्षम्यताम्, इदं शयितम् इति भवति तत्र। इदं शयितम् इति भवति, परन्तु इदं तु अधिकरणार्थे अस्ति इति कृत्वा तत्र प्रथमा विभक्त्याम् अस्ति। अतः तत्र इदम् इत्यस्य शयितम् इत्यनेन षष्ठीविभक्ति प्राप्नोति वा तत्र भवति इति चिन्तयामि। न तथा नास्ति। अत्र इदानीं शेते इति वाक्यं लटिवाक्यं स्वीकृत्य वदतु। शेते इति अस्ति चेत् इदमेव वाक्यं शेते इति पदेन सह लटिवाक्यं कुर्मः चेत् कथं भवति वाक्यम्? ओके, एते तत्र एषाम् इति अस्ति, शेते इति अस्ति, तत्र तु कर्ता तत्र तु किञ्चित् भ्रमः जायते। एकनिमिषं भगिनि, अन्य कोऽपि वक्तुम् इच्छति वा? उषा भगिनी, प्रयत्नं करोमि भगिनि। शयितं लटिवाक्यं शेते रामः, शेते रामः, तत्र यद् वाक्यम् अस्ति तत् स्वीकृत्य। ओके, इदम् येषां शयितम्, इदम् इति अयं शयिते लटिवाक्यम्। अयं शेते इति लट् प्रत्ययः आत्मनेपदी शेते। सो इदम् इति शब्दस्य इदं येषां शयितम्, इदम् अयम् इमौ इमे इदम् एव इदम् इमे इमानि। न, अत्र त प्रत्ययः अधिकरणार्थे अस्ति इति कृत्वा अत्र अधिकरणं किम् अस्ति? त प्रत्ययः अत्र इन् दिस् वाक्यं भगिनि, इदं येषां शयितम् इति थ प्रत्ययः अधिकरणार्थे इदम् इति सूचयति। इदम् इति प्रथमा विभक्तौ अस्ति इत्यनेन इदम् एव सूचयति। शयितम् इत्यनेन इदं येषां शयितम्। एकक्षणं तर्हि इदम् इति अधिकरणम् इति अवगतम्। इदम् इति अधिकरणं प्रथमाविभक्तौ अस्ति इति अवगतं। तर्हि इदानीं तादृशपदं भवत्याः वाक्ये लटिवाक्ये अस्ति चेत् का विभक्तिः भवेत्? अस्मिन् शेते। तर्हि अस्मिन् शेते येषाम् इति किम् अस्ति अत्र? येषाम् इति षष्ठीविभक्ति बहुवचनं। इदं येषां शयितं षष्ठीविभक्ति बहुवचनं। थ प्रत्ययः अस्ति चेत् षष्ठीविभक्ति अधिकरणवाचिनश्च इत्यनेन षष्ठीविभक्ति भवति। अधिकरणवाचिनश्च बहुवचनमपि अस्ति। ओके, येषां षष्ठी न, येषां षष्ठी एव। कर्तृपदम्, येषाम् इति कर्तृपदम्, कर्तृपदं कर्ता षष्ठीविभक्ति भवति अधिकरणवाचिनश्च इत्यनेन। अत्र कर्ता इति कथम् अवगतं शुभदा भगिनी? प्रत्ययेन न उक्तम्। अधिकरणवाचिनश्च इत्यनेन प्रथमं तु अधिकरणवाची यः शब्दः तस्य सः उक्तः भवति क्त प्रत्ययेन, अतः तत्तु प्रथमा विभक्त्यां भवति इति कृत्वा इदम् इति अधिकरणवाची शब्दः।
तदनन्तरम् इदं शयितं शयितम् इति क्तप्रत्ययान्त तर्हि अत्र कर्ता तु अनुक्तः अस्ति कर्ता इति कथम् अवगतम्? कर्ता इति कथम् अवगतम्? तत्र अधिकरणवाचिनस्य इति सूत्रेण षष्ठी विभक्ति प्राप्नोति। न न अधिकरणवाचिनस्य इति कर्ता अनुक्त अस्ति अवगतम्? कर्ता अनुक्त अस्ति इति जानामि कर्ता परन्तु कर्ता एव अनुक्तः इति कथं जानाति? प्रत्ययेन तु अधिकरणवाचिनं पदम् उक्तं भवतु परन्तु अत्र येषाम् इति कर्ता एव इति कथम् अवगतवती? कर्मकधातुः अस्ति। उत्तमम् उत्तमम्। चेते इति तत्र अकर्मकधातुः अस्ति खलु, कर्मपदं कदापि न सम्भवति, अतः कर्ता एव भवेत्, अन्यत् भवितुं न अर्हति, कर्ता एव भवेत्। तर्हि वाक्यं लटिवाक्यं कथं भवति? ते अस्मिन् शेरते इति भवेत् खलु। इमे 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 अस्मिन् शेरते इति लटिवाक्यम्। इमे अस्मिन् शेरते इति लटिवाक्यम्। इदानीं तत्र प्रत्येकं पदं स्वीकृत्य तप्रत्ययः अधिकरणार्थे अस्ति चेत् कथं भवति वाक्यम् इति किञ्चित् प्रतिपादयित्वा वदतु। इमानि अपि भवितुम् अर्हति वा भगिनि? इमानि इति वा? इमानि तथा वक्तुम् इच्छति चेत् तथा वक्तुं शक्नोति खलु। इमानि इत्यस्य अपि येषामेव भवति खलु। इमानि वा किमपि भवतु नाम। इमे अस्मिन् शेरते, अत्र शेरते इत्यस्य प्रत्ययस्य योगे तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रेण प्रत्ययः क्षम्यतां शेरते इत्यस्य प्रत्ययस्य योगेन शयित इति भवति। भावे प्रयोगे शयितम् इति भवेत्। प्रत्ययस्य योगे अधिकरणवाचिनश्च इत्यनेन अधिकरणम् उक्तं भवति, तर्हि तस्य प्रथमा विभक्तिः भवति। तर्हि इत्यनेन उक्तं भवति इति न, द्रव्यगतिप्रतिवसानार्थेभ्यः इत्यनेन तप्रत्ययः अधिकरणार्थे विहितः अस्ति इति कृत्वा प्रत्ययस्य अर्थः अधिकरणम् इति कृत्वा प्रत्ययः उक्तः। तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः क्षम्यताम् तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इत्यनेन अधिकरणवाची भवति। तदनन्तरम् अधिकरणवाचिनश्च इत्यनेन तस्मिन् षष्ठी विभक्तिः भवति। क्षम्यताम् अधिकरणवाची पदम् उक्तं भवति प्रत्ययेन इति कृत्वा तस्मिन् प्रथमा विभक्ति भवति, अभिहिते प्रथमा। तर्हि अधिकरणवाची शब्दस्य प्रथमा विभक्ति, अतः इदम् इति भवति। इदं तम् इति प्राप्नुमः। तदनन्तरम् अधिकरणवाचिनश्च इत्यनेन अस्मिन् धातोः कर्म तु नास्ति, कर्ता अनुक्तः अस्ति। तर्हि कर्तृकर्मणः कृति इति सूत्रेण षष्ठी विभक्ति भवति। तस्य निषेधः न लोकाव्ययनिष्ठा खलर्थतॄणाम् इत्यनेन भवति। तस्य निषेधः भूत्वा अधिकरणवाचिनश्च इत्यनेन कर्तृपदस्य षष्ठी भवति, अतः तस्य एषाम् इति भवति। तर्हि इदम् एषां शयितम् इति भवति। सम्यक् सम्यक्, बहु सम्यक्। तर्हि इदानीं कयोः पदयोः समासः भवितुम् अर्हति षष्ठी इति सूत्रेण? तस्य तदन्त
एषाम् इत्यस्य एषाम् इति अधिकरणवाचिनश्च इत्यनेन एषाम् इति वयं प्राप्नुमः। एषाम् इत्यस्य एषाम् इत्यस्य केन सह समासः? शयितम् इत्यनेन सह समासः न भवति। हा, एषाम् इत्यस्य शयितम् इत्यनेन सह समासः प्राप्तः अस्ति केन सूत्रेण? प्राप्तः अस्ति षष्ठी इति सूत्रेण। तस्य निषेधः क्रियते। निषेधः, आम् आम्, अधिकरणवाचिना च इति सूत्रेण निषेधः क्रियते इति अस्ति। एवमेव तत्र अन्यानि अपि उदाहरणानि अस्माभिः पूर्वं परिशीलितं विस्तृतरूपेण। एवमेव अन्यानि उदाहरणानि, इदम् येषाम् आसितम्, इदम् अहेः सुप्तम्, इदं वनकपेः यातम् इति सर्वत्र एवमेव चिन्तनीयं। न कोऽपि भेदः। अस्मिन् इमे भुञ्जते, एवमेव सर्वत्र चिन्तनीयं। सर्वत्र येषां भुक्तम् इत्यनयोः समासः प्राप्तः तस्य निषेधः, येषाम् अशितम् इत्यनयोः समासः प्राप्तः निषेधः, येषां गतम् इत्यनयोः समासः प्राप्तः निषेधः इत्येवं रीत्या चिन्तनीयं सर्वत्र। तर्हि अनेन भवति वा कृज् योगे षष्ठी इति वार्तिकेन भवति? किं कृद्योगे? कर्तृकर्मणोक् इति अनेन षष्ठी न प्राप्ता खलु? षष्ठी निषिद्धः खलु? षष्ठी निषिद्धः, परन्तु अधिकरणवाचिन अनेन षष्ठी विधानं भवति। किन्तु यत् समासः भवति इति वार्तिकमस्ति न, कृज् योगे षष्ठी इति भवेत् समासः। कृद्योगे षष्ठी समस्यते इति वा? आम्, न, तदस्ति, वार्तिकम् अस्ति। वार्तिकं केवलं तत्र षष्ठी इति सूत्रस्य स्पष्टीकरणमेव करोति, परन्तु समासविधानं तु षष्ठी इति सूत्रेण एव विधीयते। अस्तु, षष्ठी इति सूत्रेण समासः प्राप्तः, तादृशसमासस्य निषेधः कृतः अस्ति अधिकरणवाचिना च इति सूत्रेण। एतानि सर्वाणि उदाहरणानि वयं पश्यामः चेत् सर्वत्र तत्र धातुः अकर्मकः अस्ति। प्रायेण धातुः अकर्मकरूपेण प्रयुक्तः अस्ति। न, अकर्मकरूपेण प्रयुक्तः अस्ति इति मया उक्तं खलु। अकर्मकरूपेण इति प्रयुक्तः अस्ति इति मया उक्तं। तर्हि तत्र इति कृत्वा तत्र केवलं कर्तुः एव उल्लेखः अस्ति, कर्मणः उल्लेखः नास्ति अत्र। परन्तु यथा भवती वदति भुक्तमिति तु सकर्मकधातुः, तत्र कर्मपदमपि सम्भवति। यदा कर्मपदस्य विवक्षा अस्ति तत्र का गतिः इति अस्माकं प्रश्नः जायते। एतावता यद् उक्तं तद् अवगतं वा सर्वैः? कोऽपि संशयः अस्ति वा? क्षम्यतां भगिनी, सूक्ष्मतया पुनः वदतु भगिनी। अस्तु, तर्हि पश्यतु, अत्र अधिकरणवाचिना च इति सूत्रमस्ति खलु। इदं तु समासस्य निषेधकसूत्रमस्ति। षष्ठी इति समासस्य निषेधकसूत्रम् अधिकरणवाचिना च इति सूत्रं। तत् सूत्रं वदति अधिकरणार्थे यः तप्रत्ययः विहितः अस्ति तस्य षष्ट्यन्तपदेन सह समासः न भवति इति वदति। तर्हि अत्र समासार्थं षष्ट्यन्तं पदं भवेत्, अनन्तरं तप्रत्ययान्तशब्दः भवेत्, यः अधिकरणार्थे भवेत्। इदानीं तादृशपदद्वयम् अपेक्षितमस्ति। षष्ट्यन्तं पदम् अधिकरणार्थे तप्रत्ययः भवेत्। तर्हि इदानीं प्रश्नः अस्ति, षष्ट्यन्तं पदं किं भवितुम् अर्हति, अपि च तप्रत्ययान्तशब्दः अधिकरणार्थे केन सूत्रेण विहितः अस्ति इति प्रश्नद्वयमस्ति। तर्हि तदर्थं वयं वदामः अत्र अधिकरणार्थे तप्रत्ययः, तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति सूत्रेण न श्रूयते भगिनि। न भगिनी गतवती, कनेक्षन् अस्ति। He left a meeting. Internet. आगच्छतु। Is it only for me or everybody has internet?
Yeah, we No. cannot. No, she's not there. Adana agatat. मध्ये I am not hearing actually. क्षम्यतां, श्रूयते वा? अधुना श्रूयते भगिनि। क्षम्यताम्, अस्तु अस्तु। तर्हि मया किम् उक्तम् इति चेत् तत्र तप्रत्ययः अधिकरणार्थे भवेत्, अनन्तरं षष्ट्यन्तं पदं भवेत् इति पदद्वयं भवेत्। तर्हि इदानीम् अधिकरणार्थे तप्रत्ययः केन सूत्रेण भवति इति चेत् तोधिकरणे च द्रव्यगतिप्रत्यवसानेभ्यः इति सूत्रेण तप्रत्ययः अधिकरणार्थे विहितः भवति खलु। यदा तप्रत्ययः अधिकरणार्थे विहितः, इदानीं तप्रत्ययः कर्मार्थे विहितः चेत् किम् उक्तं भवति? कर्म उक्तं भवति। कर्म उक्तं भवति। इदानीम् अधिकरणार्थे तप्रत्ययः अस्ति चेत् किम् उक्तं भवति? अधिकरणार्थे तप्रत्ययः अस्ति चेत् प्रथमाविभक्ति भवति भगिनि। कस्य? अधिकरणस्य। अधिकरणस्य। कर्मार्थे तप्रत्ययः विहितः चेत् कर्म उक्तं भवति, अधिकरणार्थे तप्रत्ययः विहितः चेत् अधिकरणम् उक्तं भवति। सम्प्रदानार्थे तप्रत्ययः विहितः अस्ति इति चिन्तयतु, तदानीं किम् उक्तं भवति? सम्प्रदानमेव इति तावत् इदानीम् अवगतं खलु। तर्हि इदानीं तत्र पदद्वयम् अस्ति। तप्रत्ययः अस्ति, अधिकरणार्थे विहितः अस्ति, अपि च अधिकरणम् अस्ति, अधिकरणस्य प्रथमाविभक्तिः अपि अस्ति। यथा अस्माकम् उदाहरणे इदं शयितं, शयितम् इत्यत्र शीङ् धातुतः तप्रत्ययः अधिकरणार्थे विहितः अस्ति। तत्र अधिकरणम् इदम् आसनम् इति चिन्तयतु। इदम् आसनम् इति चिन्तयति चेत् तत्र आसनमेव अधिकरणम्, आसनम् अधिकरणम्। अतः आसनस्य प्रथमाविभक्तिः, आसनस्य प्रथमाविभक्तिः। तर्हि आसनं शयितम् इति वाक्यं भवति, आसनं शयितं। तर्हि इदानीं तत्र यदा शयनक्रिया भवति तदानीं कश्चन कर्ता भवेत् खलु। तत्र कर्तारं विना तत्र शयनक्रिया न भवति। तर्हि अत्र कर्ता कश्चन भवेत्। तर्हि इदानीं कश्चन पुरुषः अस्ति इति चिन्तयतु, रामः इति। रामः शयनं करोति। तर्हि अत्र रामः शेते इति वाक्यमस्ति, रामः आसने शेते इति वाक्यम्। ओके, रामः आसने शेते। तर्हि इदानीं शेते इत्यस्य स्थाने तत्र तप्रत्ययम् अधिकरणार्थे तप्रत्ययः अस्ति शयितं। तर्हि रामः आसने शेते इति एव वाक्यम् इदानीम् अधिकरणार्थे तप्रत्ययः अस्ति चेत् वाक्यं कथं भवति? अस्मिन् सहिते क्षीयते, अस्मिन् सहितं। तत्र रामः इति कर्ता अस्ति, तस्य का गतिः? तृतीया। सामान्यतया तृतीया विभक्तिः भवति, कर्तृकरणयोः तृतीया इत्यनेन सामान्यतया तृतीया विभक्तिः भवति। परन्तु अत्र यदा तप्रत्ययः अधिकरणार्थे विहितः अस्ति तदानीं तत्र इदानीमेव सूत्रं पठितं खलु, अधिकरणवाचिनश्च इति सूत्रेण कर्तुः षष्ठीविभक्तिः भवति। अतः तर्हि रामः इत्यस्य षष्ठीविभक्तिः किं भवति? रामस्य आसनं, रामस्य आसनं शयितम् इति वाक्यं भवति। ओके, रामस्य आसनं शयितम् इति वाक्यं भवति। इदानीं रामस्य अपि च शयितम् इत्यनयोः समासः भवति वा इति चेत् न भवति, न भवति, समासः न भवति। तदेव अनेन अधिकरणवाचिनः च इत्यनेन समासः निषिद्धः। ओके, अवगतं खलु इदानीं? धन्यवादः भगिनी। अस्तु, तर्हि एतत् सर्वं दृष्टं। तर्हि इदानीं तत्र कुत्र एतानि सर्वाणि उदाहरणानि अस्माभिः पूर्वं परिशीलितानि, यतः पुनः न कुर्मः। तर्हि इदानीम् अत्र
भगिनी अत्र वंशीभगिन्या उक्तं तत्र भुज् धातुः सकर्मकः अपि भवितुम् अर्हति। तत्र मातुः पुस्तके दत्तमस्ति तस्मिन् स्थिते तु कर्तुः अपि च कर्मणः षष्ठी भवति इति। तदेव अस्माकं विषयः इदानीं। तत् कथं भवति इति प्रश्नः। द्वयोः भवति इति तु उदाहरणं दृष्ट्वा वयं ज्ञातुं शक्नुमः। यथा भवती वदति कर्तुः कर्मणः द्वयोः अपि षष्ठी भवति इति सत्यमेव। तत् कथं प्राप्यते, केन सूत्रेण प्राप्यते इति विषयः अस्ति। तर्हि इदानीम् अत्र किञ्चित् अग्रे गच्छामः। अस्तु, अरुणा भगिनी पठितुम् इच्छति वा? आं भगिनि, किं पठनीयं भगिनि? एकस्मिन् वाक्ये कर्तुः कर्मणः च द्वयोः प्राप्तिः चेत् यदि कर्तोः अधिकरणे च द्रव्यगतिप्रत्यय अवसानार्थेभ्यः इति सूत्रेण अधिकरणार्थे ताप्रत्ययः विहितः तर्हि एकस्मिन् वाक्ये कर्तुकर्मणो द्वे अपि अनुक्ते भवति अर्हतः। कर्मणि कर्तुकर्मणि क्षम्यताम् अपि अनुक्ते भवितुम् अर्हतः। एवं चेत् अधिकरणवाचनश्च इति सूत्रेण अधिकरणवाचनस्य प्रयोगे अनुक्तकर्तुः षष्ठी विभक्ति भवति वा न चेत् अनुक्तकर्मणः भवति वा चेत् द्वयोः अपि भवति वा। ओके, अत्र प्रश्न उदेति वयं पूर्वं कर्तृपदं किं विभक्ति भवति वयं पठितवन्तः। अधुना एकस्मिन् वाक्ये कर्तु कर्मण द्वयोपि प्राप्तिः अस्ति चेत् अधिकरणार्थ इति सूत्रेण कर्ता वा कर्ता अधिकरण वा कर्ता अनुक्तकर्ता षष्ठी वा नो चेत् अनुक्तकर्म भवति वा न चेत् द्वयोः अपि भवति वा इति संशय समीचीनं भवति। कस्य षष्ठी विभक्तिः भवति, केन सूत्रेण भवति? अधिकरणवाचिनश्च इत्यस्य कार्यं कुत्र भवति? कर्मणः विषये भवति वा, कर्तुः विषये भवति वा, नो चेत् द्वयोः विषये अपि भवति वा इति कथं जानीमः इति प्रश्नः। सूत्रे तु किमपि न उक्तम्। अधिकरणवाचिनश्च इत्यनेन अधिकरणार्थे तप्रत्ययः विहितः अस्ति चेत् षष्ठीविभक्तिः भवति इति एव उक्तं। तर्हि कस्य भवति इति न उक्तं। तर्हि इदानीं तद् अस्माभिः निर्णेतव्यं, कस्य षष्ठीविभक्तिः भवति इति अस्माभिः निर्णेतव्यं। तर्हि अत्र अस्तु भगिनि, धन्यवादः। इदानीं धन्यवादः। इदानीम् अनन्तरं किम् अनिमा भगिनी पठितुम् इच्छति वा अथवा केवलं शृणोति इति उक्तवती खलु? अस्तु अस्तु, तर्हि उमा भगिनी पठितुम् इच्छति वा? पठतु। अस्तु, विजया भगिनी पठतु। आम् महोदय, अस्य प्रश्नस्य समाधानार्थं किञ्चित् सूत्रक्रमविषये चिन्तनीयं भवति। सप्रत्ययान्तशब्दः तु कृदन्तः वर्तते इति कारणेन कर्तृकर्मणोः कृति इति सूत्रेण कृत्योगे अनुक्तकर्तरि कर्मणि च षष्ठी स्यात्, कर्तरि कर्मणि च षष्ठी स्यात्। किन्तु अस्य सूत्रस्य नियमनं क्रियते उभयप्राप्तौ कर्मणि इत्यनेन। उभयप्राप्तौ कर्मणि इति सूत्रेण कर्तृकर्मणोः उभयोः प्राप्तिः यस्मिन् कृति वर्तते तत्र कर्मण्येव षष्ठी विभक्तिः भवति, न तु कर्तरि। पुनः न कलतृनाम इति सूत्रेण कर्तृकर्मणोः कृति इति सूत्रेण प्राप्तायाः षष्ठ्याः प्रतिषेधः भवति। अनेन ला उ उक् अव्यय निष्ठा फलत् नित्य एतेषां
प्रयोगे षष्टिविभक्तिः न भवति। त्रिण् एतेषां त्रिण् एतेषां प्रयोगे षष्टिविभक्तिः न भवति। पुनः अधिकरणवाचिनश्च इति सूत्रेण अधिकरणवाचिनः तस्य प्रयोगे षष्टिविभक्तिः भवति इति उक्तम्। अधिकरणवाचिनश्च इति सूत्रं तु न लोकव्ययनिष्ठकलर्तॄणाम् इत्यस्य अपवादः अस्ति। अत्र इदानीं तप्रत्ययान्तशब्दः कृदन्तं वर्तते इति वयं जानीमः। अतः तत्र इति कारणेन कर्तृकर्मणोः कृति इति सूत्रेण कृत्योगे अनुक्तः कर्तरि अनन्तरं कर्मणि अपि षष्ठी स्यात्। यत्र उक्तं नास्ति तत्र कर्तरि कर्मणि अपि षष्ठी भवति इति। किन्तु अस्य सूत्रस्य नियमनं क्रियते उभयप्राप्तौ कर्मणि इत्यनेन। उभयप्राप्तौ कर्मणि इति सूत्रेण कर्तृकर्मणोः उभयोः प्राप्तिः कर्तृः अनन्तरं कर्मणोः उभयोः प्राप्तिः अस्मिन् कृदन्तः इति वर्तते। कर्मणि एव अत्र षष्टिविभक्तिः भवति। कर्तृकर्मणोः उभयोः प्राप्तिः अस्ति अपि परन्तु अत्र कर्मणि एव षष्टिविभक्तिः भवति न तु कर्तरि। पुनः न लोकव्ययनिष्ठकलर्तॄणां कलर्तॄणां सूत्रेण कर्तृकर्मणयोः कृति इति सूत्रेण प्राप्तायाः षष्टिः प्रतिषेधः भवति। इदानीम् उभयप्राप्तिः भवति, अत्र उभयोः अस्ति अपि अत्र कर्मणि एव षष्टिविभक्तिः भवति इति तत्र दत्तं। परन्तु अत्र कर्तृकर्मणयोः कृति इति सूत्रेण प्राप्तायाः षष्टिः अत्र लोकव्ययनिष्ठकलर्तॄणाम् इति सूत्रेण प्रतिषेधः भवति। अनेन ल उ उक् अव्ययनिष्ठकलर्तृ तृण् इत्येतेषां प्रयोगे षष्टिविभक्तिः भवति। अत्र तृण् इति प्रत्ययोजनेन अत्र ला उ उक् अव्ययनिष्ठ अत्र षष्टिविभक्तिः न भवति इति तत्र दत्तम्। पुनः अत्र अधिकरणवाचिनश्च इति सूत्रेण अधिकरणवाचिनः यस्मिन् अस्ति तत्र इक्त इति प्रयोगे षष्टिविभक्तिः भवति इति उक्तम्। अधिकरणवाचिनः यत्र भवति तत्र कृदन्तविषये षष्टिविभक्तिः भवति इति उक्तम्। अधिकरणवाचिनश्च इति सूत्रं तु न लोकव्ययनिष्ठकलर्तॄणाम् इत्यस्य अपवादः अस्ति। अतः अधिकरणवाचिनश्च इत्यनेन एव षष्टिविभक्तिः भवति, न तु न लोकव्ययनिष्ठकलर्तॄणाम् इति। एतत्तु अत्र अपवादसूत्रमस्ति। अधिकरणवाचिनस्य अपवादसूत्रमस्ति न लोकव्ययनिष्ठकलर्तॄणाम् इति सूत्रम्। समीचीनम् इति अस्माभिः इदानीं चर्चितं। तर्हि इदानीं विजयलक्ष्मी भगिनी अग्रे केवलं पुनस्मरणमस्ति। अत्र सूत्रस्य क्रमः कथमस्ति इति एकवारं प्रतिपादयतु पठित्वा। अधोभागे कोष्टके अष्टाध्याय्याः आधारेण सूत्राणां क्रमः उच्यते। षष्टिसम्बद्धसूत्राणि कर्तृकर्मणोः कृति इति प्रथमं सूत्रं। कृद्योगे कर्तुः कर्मणः च षष्टि भवति इति विधायकसूत्रम्। अग्रिमं सूत्रमस्ति उभयप्राप्तौ कर्मणि। अत्र कर्तृकर्मणोः कृति इत्यस्य नियमनं भवति। नियमयति यत् कर्तृकर्मणोः षष्ठी भवति परन्तु उभयप्राप्तौ कर्मणि इत्यस्य एव प्राधान्यम् इति नियमयति। अत्र एतत् नियमसूत्रं तस्य च वर्तमाने इति अग्रिमं सूत्रं मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन वर्तमानार्थे विहितस्य क्तस्य योगे षष्ठी भवति। कर्तुः क्तस्य च वर्तमाने इत्यनेन सूत्रेण
एतत्तु अपवादसूत्रं अपवादसूत्रं न लोकाव्ययनिष्ठा खलर्थतॄणाम् इत्यस्य अपवादसूत्रम् अस्ति तस्य च वर्तमाने इति सूत्रम् मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन वर्तमानार्थे विहितस्य तस्य योगे षष्ठी भवति कर्तुः षष्ठी भवति तस्य च वर्तमाने इत्यनेन सूत्रेण तस्य एतत् लोकाव्ययनिष्ठा खलर्थतॄणाम् इत्यस्य अपवादसूत्रमस्ति अग्रिमं सूत्रमस्ति अधिकरणवाचिनश्च तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इत्यनेन अधिकरणार्थे विहितस्य तस्य योगे षष्ठी भवति अधिकरणवाचिनश्च इति सूत्रेण एतदपि न लोकव्ययनिष्ठा खलर्थतॄणाम् इत्यस्य अपवादसूत्रमस्ति अतः एतस्य कार्यमेव भवति न लोकव्ययनिष्ठा खलर्थतॄणाम् इति कर्तुकर्मणोः कृति इति प्राप्ता षष्ठी प्रतिषिध्यते न लोकव्ययनिष्ठा खलर्थतॄणाम् इति कर्तृकर्मणोः कृति सूत्रस्य निषेधकसूत्रमस्ति एतस्य पुनः अधिकरणवाचिनश्च इति अपवादसूत्रमस्ति अतः अन्ततो गत्वा अधिकरणवाचिनश्च इति सूत्रस्य एव प्राधान्यं भवति इति तेन कार्यं विहितः भवति अधिकरणार्थे प्रत्ययः अस्ति चेत् अनेन एव विहितः भवति इति तु सत्यं परन्तु कस्य इति तु इदानीमपि प्रश्नः अस्ति कस्य विहितं भवति इति प्रश्नः कर्तुः वा कर्मः इत्यस्य वा इति कर्मणः वा इति प्रश्नः एतादृश कर्मणः इति वा इत्यस्य प्रश्नः इतोपि अग्रे वदतु नास्ति एतादृशक्रमं मनसि निधाय अग्रे उदाहरणं नीत्वा पश्यामः येषाम् इदं भुक्तम् ओदनस्य इति वाक्यम् अस्मिन् उदाहरणे भुज् इति धातुतः अधिकरणार्थे क्तप्रत्ययः विधीयते भुक्त इति प्रातिपदिकं निष्पन्नम् भुक्तम् इति भुक्त तस्य भुक्तम् इति अस्तु नपुंसकलिङ्गे भुक्तम् इति रूपं भवति अधिकरणार्थे भुक्तम् इति क्तप्रत्ययान्तस्य योगे अधिकरणवाचिनश्च इति सूत्रेण षष्ठीविभक्तिर्भवति इत्युक्तम् अस्माकम् उदाहरणे तु कर्ता कर्म च द्वयमपि अनुक्तम् सत्यम् अत्र उक्तं तु केवलम् अधिकरणम् अस्ति अधिकरणस्य क्तप्रत्ययान्तरूपम् अपि च सप्तमी अधिकरणार्थे क्तप्रत्ययान्तरूपं भुक्तम् इति नपुंसकलिङ्गे रूपम् अस्ति इदानीम् अधिकरणवाचिनश्च इति सूत्रेण षष्ठीविभक्तिः भवति परन्तु कस्य भवति इति नोक्तम् अस्माकम् उदाहरणे तु कर्ता कर्म च द्वयमपि अनुक्तं सत्यम् येषाम् इदं भुक्तम् ओदनस्य इति उदाहरणस्य लटि वाक्यमेव सम्भवति इमे अस्मिन् ओदनं भुञ्जते इति लटिवाक्यम् एवं सम्भवति लटिवाक्यम् एवं सम्भवति इमे अस्मिन् ओदनं भुञ्जते इति अत्र कर्ता इमे कर्म ओदनम् अधिकरणम् अस्मिन् भुञ्जते इति क्रियापदम् अत्र अस्मिन् इति स्थाली इति किमपि वा भगिनि यत्किमपि स्वीकर्तुं इदम् इत्यनेन इदम् अत्र उपविशतु इति यदा वदामः तदा तथैव अत्र इदम् आसनम् अथवा यत्किमपि भवितुमर्हति अस्तु
भुञ्जते इति क्रियापदम् अस्मिन् वाक्ये कर्ता कर्म च उल्लेखितं वर्तते कर्ता अत्र इमे ओदनम् इति कर्मपदम् अस्मिन् इति अधिकरणं भुञ्जते इति क्रियापदम् अत्र क्षम्यतां भगिनि अत्र इदम् इति पदम् अस्ति चेत् तत्र भ्रमः भवति चेत् इदम् इत्यस्य स्थाने आसनम् अथवा कटः अथवा किमपि स्थापयतु क्लेशः नास्ति कटे उपविशति कटे अत्र तु भुञ्जते इति अस्ति खलु स्थाली इति भवेत् स्थाल्यां भुञ्जते इति स्थाल्याम् अस्तु इमे स्थाल्याम् ओदनं भुञ्जते अधिकरणवाचिनश्च इति सूत्रेण अधिकरणवाचिनः तस्य प्रयोगे षष्ठी विभक्तिर्भवति इत्युक्तम् सूत्रे कर्तुः भवति वा नो चेत् कर्मणः भवति वा इति नोक्तम् परन्तु सूत्रक्रमम् आधारीकृत्य वयं पश्यामः चेत् आदौ कर्तृकर्मणोः कृति इति सूत्रेणैव कृद्योगे षष्ठी प्राप्ता आसीत् कर्तुः कर्मणः च तस्य नियमनं क्रियते उभयप्राप्तौ कर्मणि इति सूत्रेण तर्हि यत्र उभयप्राप्तिः अस्ति एकस्मिन् एव कृति तर्हि कर्मणि एव षष्ठी स्यात् उभयप्राप्तौ कर्मणि इत्यस्य आधारेण अतः अस्माकं प्रकृत उदाहरणे कृद्योगे कर्मणः एव षष्ठी स्यात् न तु कर्तुः अतः एभिः इदं भुक्तम् ओदनस्य इति वाक्यं स्यात् श्रूयते वा आं भगिनि अस्तु कुत्र एभिः इदं भुक्तम् ओदनस्य इति वाक्यं स्यात् अतः एभिः इदं भुक्तम् ओदनस्य इति वाक्यं स्यात् परन्तु येषाम् इदं भुक्तम् ओदनस्य इति वाक्यं दृश्यते व्याख्यानेषु तर्हि तत् कथं सिद्ध्यति इति चिन्तनीयम् उभयप्राप्तौ कर्मणि इति सूत्रं तु वदति कर्मणः एव षष्ठी विभक्तौ भवति इति अतः एभिः इदं भुक्तम् ओदनस्य इत्यत्र किम् अस्ति इत्यत्र उभयप्राप्तौ इत्यनेन कस्य भवति षष्ठी कर्मणः भवति अत्र इदम् इति तु कर्ता इदम् इति अधिकरणम् अस्ति खलु सत्यम् इदम् अस्मिन् इत्यस्य इदम् इति अभवत् एभिः इति तृतीया अस्ति कर्म किं कर्ता किम् अत्र एभिः इति तृतीया अस्ति अतः तदेव कर्ता वा यतोहि उभयप्राप्तिः अस्ति खलु कर्ता अपि अस्ति कर्म अपि ओदनस्य ओदनम् इत्यस्य ओदनस्य इति अभवत् तत् कर्मपदं भुक्तम् इति तु क्रियापदमस्ति अतः इदम् इति अधिकरणार्थे प्रथमविभक्ति अस्मिन् इत्यस्य प्रथमविभक्ति इदम् इति अभवत् परन्तु पुस्तकेषु येषाम् इदं भुक्तम् ओदनस्य इति वाक्यं दृश्यते व्याख्यानेषु तत्र येषाम् इति अपि षष्ठी ओदनस्य इत्यपि षष्ठी इदं तु अधिकरणवाचिनः प्रथमा भुक्तं तु क्रियापदं तत्र कथम् इति चिन्तनीयम् अस्तु समीचीनं धन्यवादः भगिनि धन्यवादः इदानीं किं कः पठति तत्र श्रीराम महोदय पठितुम् इच्छति वा नमस्कारः पठामि नमस्कारः अस्तु अधिकरणवाचनश्च इति सूत्रमेव पठामि खलु
अधिकरणवाचिनश्च इति सूत्रेण अधिकरणवाचिनः इति सूत्रस्य न्यासव्याख्यायाम् एवम् उक्तम्। पश्यति सम्यक् अग्रिम अधिकरणवाचिनश्च इति सूत्रस्य न्यासव्याख्यायाम् एवम् उक्तं यत् यत्र कर्ता एव सम्भवति तत्र कर्तरि षष्ठी भवति। यथा इदम् येषाम् आसितम् इति अस्य एव लटिवाक्यम् अस्ति अस्मिन् इमे आसते। अत्र आसेः आस् धातोः अकर्मकत्वात् कर्ता एव सम्भवति न कर्म। यत्र तु कर्म कर्ता च द्वयमपि सम्भवति तत्र उभयत्रापि षष्ठी भवति। यथा इदं येषां भुक्तम् ओदनस्य इति भुञ्जेः भुञ्ज धातोः सकर्मकत्वात् कर्म अपि अस्ति एव ओदनः। उभयप्राप्तौ कर्मणि इति नियमः कस्मात् न भवति कर्तृकर्मणोः कृति इत्यस्याः षष्ट्याः प्राप्तेः एव नियमः विज्ञायते। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति वा। अस्तु, अत्र सूत्रक्रमम् आधारीकृत्य किञ्चित् अस्ति। अस्तु, अधिकरणवाचिनश्च अस्तु। प्रकृत उदाहरणम् एवमस्ति। इदम् एभिः इदं भुक्तम् ओदनस्य इति तत्र भुक्तम् इति पदम् अधिकरणार्थे अस्ति। अस्मिन् भुञ्जते इमे अस्मिन् भुञ्जते ओदनम् ओदनम् इति कर्मपदम् इमे इति कर्तृपदम् अस्मिन् इति प्रायः पात्रं भवति। इदं पात्रम् इति स्वीकर्तुं शक्नुमः। अस्मिन् पात्रे भुञ्जते इति क्रियापदम् अस्ति, बहुवचने अस्ति। तर्हि इदानीं भुञ्जते इति भुज् धातोः यदि इक्तप्रत्यान्तरूपम् अधिकरणार्थे विवक्षितः अस्ति चेत्, रूपं विवक्षितम् अस्ति चेत् तर्हि भुक्तम् इति भवति। अधिकरणम् उक्तम् अस्ति इति कृत्वा अस्मिन् इति इदं शब्दस्य तत्र प्रथमारूपं भवति इदम् इति। तर्हि अवशिष्टौ स्तः कर्ता अपि च कर्म। इदानीं किं कथमस्ति चिन्तनम् इति चेत् तत्र कृति कृत्पते परे सामान्यतया कर्तृकर्मणो कृति इति अस्ति। इदानीं कृतिपरे कर्तुः वा कर्मणः वा षष्ठी भवति। यदि द्वयमपि एकस्मिन् वाक्ये एव अस्ति, कर्ता अपि अस्ति कर्म अपि अस्ति, तर्हि उभयप्राप्तौ कर्मणि इति सूत्रेण तत्र कर्मणः एव षष्ठी न तु कर्तुः। अत्र प्रश्नः उदेति तु अस्माकं वाक्यम् एवमस्ति, येभिः इदं भुक्तं ओदनस्य इति अस्ति। न येषामिदं भुक्तं ओदनस्य इति, येषां भुक्तं ओदनस्य इति, इदं येषां भुक्तं ओदनस्य इति। येभिः इदं भुक्तं ओदनस्य इत्यत्र सुलभः एव अस्ति। तत्र उभयप्राप्तौ कर्मणि इत्यनेन कर्मपदस्य षष्ठी जाता। इदानीं येभिः इति कर्तृकरणोः कर्तृकरणे तृतीया, कर्णयोस्तृतीया इति तृतीया तु अत्र प्रयोगः कथम् अस्ति इति चेत् येषां भुक्तम् ओदनस्य इति अस्ति, इदम् येषां भुक्तम् ओदनस्य इति अस्ति। तर्हि कर्तुः अपि षष्ठी अस्ति, कर्मणः अपि षष्ठी अस्ति। तत् कथं सम्भवति
तस्य समाधानं कथं भवति इति प्रश्नः। अत्र किं लिखितमस्ति चेत् अनन्तरस्य विधिर्वा प्रतिषेधो वा अथवा मध्ये अपवादाः पूर्वान् विधिं बाधन्ते नोत्तरान् इति परिभाषा द्वयं वर्तते। एकेन परिभाषया तत्र समाधानं कर्तुं शक्नुमः इति। अत्र क्रमं पश्यामश्चेत् तत्र प्रथममस्ति कर्तृकर्मणो कृतिः, तदनन्तरम् उभयप्राप्तो कर्मणि, तदनन्तरम् अधिकरणवाचिनश्च, तदनन्तरं नो लोकाव्यय निष्ठाकलस्तृतॄणाम् इति। इदानीं कर्तृकर्मणो कृति इति सामान्यसूत्रम् अस्ति। कृत् प्रत्यये परे कर्तुः वा कर्मणः वा षष्ठी इति। उभयप्राप्तौ कर्मणि इत्यत्र यदि द्वयमपि अस्ति तर्हि कर्मापि अस्ति कर्तापि अस्ति, तर्हि कर्मणः एव तत्र षष्ठी भवति इति सीमां स्थापयति। न लोकाव्यनिष्ठाकलतॄणाम् इति सूत्रं तु निष्ठाप्रत्यये कृत्प्रत्यय निष्ठाप्रत्यये अस्ति चेत् कर्तुः वा कर्मणः वा तत्र षष्ठी न भवति इत्येव। तु अधिकरणवाचिनश्च इति सूत्रं तत् यत् पूर्वमस्ति, निषेधकसूत्रस्य पूर्वमस्ति, तत् किं वदति चेत् कृत्प्रत्ययः अधिकरणार्थे अस्ति चेत् तर्हि षष्ठी भवति। तु अत्र सन्देहः जायते कस्य षष्ठी इति, कर्तुः वा कर्मणः वा इति। अत्र एकां परिभाषां स्वीकृत्य वयं चिन्तयितुं शक्नुमः। तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषां स्वीकुर्मश्चेत् तत्र कर्तृकर्मणो कृति इति एकं विधिसूत्रमस्ति। तत्र उभयप्राप्तौ कर्मणि इत्यनेन कर्मणः एव षष्ठी विधीयते। तदनन्तरम् अधिकरणवाचिनश्च इति सूत्रमस्ति। तर्हि अनन्तरस्य विधिर्वा प्रतिषेधो वा इत्यत्र अत्र अधिकरणवाचिनश्च इत्यनेन विधिः अस्ति। अधिकरणवाचिनश्च विधिसूत्र किं विधीयते इति चेत् षष्ठी विधीयते। कस्य विधीयते इति पृष्टे तत्र कर्मणः एव विधीयते। यतोहि उभयप्राप्तौ कर्मणि इति यत् सूत्रमस्ति तदेव अनन्तरम् अस्ति। कर्तृकर्मणो कृति इति तु अनन्तरं नास्ति, मध्ये व्यवधानम् अस्ति। उभयप्राप्तौ कर्मणि इति सूत्रं व्यवधानरूपेण तिष्ठति इति कृत्वा तत्र कर्तुः षष्ठी न भवति, कर्मणः एव षष्ठी भवति। समीचीनं वा न जानामि, एवं वदन् अस्मि किञ्चित्। न परन्तु उभयत्र दृश्यते खलु षष्ठी विभक्तिः। तदेव इदानीं तदेव उभयत्र दृश्यते खलु। अस्तु, किञ्चित् क्लेशः जातः। तर्हि किम् अस्तु, तर्हि मध्ये अपवादाय स्वीकुर्मश्चेत् प्रायः समीचीनं भवति। अधिकरणवाचिनश्च इति मध्ये अस्ति। मध्ये अपवादाः पूर्वान् विधिमेव बाधन्ते न उत्तरान् इति अस्ति। अस्तु, उभयप्राप्तो कर्मणि इति मध्ये अस्ति इति चिन्तयामि। पूर्वान् विधिमेव बाधते, कर्तृकर्मणो कृतिमेव बाधते, न तु अधिकरणवाचिनश्च इति सूत्रं न बाधते इति कृत्वा तत्र किं वदामः इति चेत् तत्रापि क्लेशः अस्ति। अग्रिमसूत्रस्य अपवादः अस्ति खलु, न लोकव्ययनिष्ठा कलर्थतॄणाम् इत्यस्य अपवादः, तद् अनन्तरविधिः अस्ति खलु। अत्र महोदय अत्र किञ्चित् पठतु, अग्रे पठतु। अस्तु, किञ्चित् भ्रमः अस्ति। अस्तु, बालमनोरमायाम् एवम् उक्तम् इदमेषां भुक्तं मोदनस्य इत्यत्र तु कर्तृकर्मणो द्वयोः अपि षष्ठी इति उभयप्राप्तौ इति नियमस्तु न प्रवर्तते। मध्ये अपवादन्यायेन कर्तृकर्मणोः कृति इति षष्ट्या एव तत्
नियम अभ्युपगमात् इति अस्तु कर्तृकर्मणो कृति इति षष्ट्या एव तत् नियम अभ्युपगमात् मध्ये अपवादन्यायेन मध्ये अपवादन्यायः पूर्वान् विधीनेव बाधते न उत्तरान् अस्तु किं मध्ये किम् अस्ति मध्ये तु उभयप्राप्तौ कर्मणि अपि अस्ति अधिकरणवाचिनश्च इति अपि चिन्तयितुं शक्नुमः किं भ्रमात्मकमस्ति महोदय अग्रे अग्रे पठति वा अग्रे अग्रे स्पष्टीकृतमस्ति अस्तु एवं वा अस्तु एतत् कथं वा सिद्ध्यति इति ज्ञातुम् अनन्तरस्य विधिर्वा प्रतिषेधो वा मध्ये अपवादाः पूर्वान् विधिं बाधन्ते नोत्तरान् इति परिभाषाद्वयं ज्ञातव्यम् एकया परिभाषा एव कार्यं सिद्ध्यति तथापि द्वयोः पठनं वयं कुर्मः अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषा अनन्तरस्य एव विधिः वा प्रतिषेधः वा अव्यहितस्य पूर्वस्यैव भवति न तु व्यवहितस्य पूर्वस्य इति परिभाषार्थः अस्यां परिभाषायां वा इति शब्दः च इति अस्मिन् अर्थे च इत्यस्मिन् अर्थे प्रयुक्तः अस्ति अस्तु उभयप्राप्तौ कर्मणि इति सूत्रे उक्तं यत् उभयप्राप्तिः यस्मिन् कृति तत्र कर्मणि एव षष्ठी स्यात् अस्मिन् सूत्रे कर्तुः षष्ठी न स्यात् इति यः प्रतिषेधः वर्तते सः प्रतिषेधः समीपवर्तिनः अव्यवहितस्य एव पूर्वस्य भवति न तु व्यवहितस्य इति उभयप्राप्तौ कर्मणि इति सूत्रं कर्तृकर्मणोः कृति इति सूत्रस्य अनन्तरं वर्तते अतः उभयप्राप्तौ कर्मणि इत्यस्मिन् यः प्रतिषेधः वर्तते सः प्रतिषेधः समीपवर्तिनः अव्यवहितस्य सूत्रस्य एव बाधां करोति अतः उभयप्राप्तौ कर्मणि इति सूत्रं कर्तृकर्मणो कृति इति सूत्रमेव बाधते फलितार्थः एव यत् अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषायाः आधारेण उभयप्राप्तौ कर्मणि इति सूत्रेण अधिकरणवाचिनश्च इति सूत्रस्य प्रतिषेधः न स्यात् एवं चेत् उभयप्राप्तौ कर्मणि इति सूत्रम् अधिकरणवाचिनश्च इति सूत्रं न भासते इत्यतः कर्तुः कर्मण च षष्ठी विभक्ति भवितुमर्हति कर्तृकर्मणो कृति इति सूत्रेण तत्र भगिनी मम किञ्चित् कर्तृकर्मणो कृति इति सूत्रं किं वदति कर्तुः वा कर्मणः एव इति अस्ति खलु कर्तुः वा कर्मणः वा इति न कर्तुः कर्मणः च षष्ठीविभक्तिः भवति इति उक्तं द्वयोः अपि भवितुम् अर्हति एकस्मिन् वाक्ये द्वयमपि अस्ति चेत् द्वयोः अपि भवितुम् अर्हति तदानीं नियमः किमर्थम् उभयप्राप्तौ इति किं वदति इति चेत् यत्र उभयप्राप्तिः अस्ति तत्र कर्मणः एव भवति कर्तुः न भवति अत्र उभयप्राप्तिः अस्ति खलु उभयप्राप्तिः उभयप्राप्तौ इति किं वदति उभयप्राप्तौ इति सूत्रे किं वदति इति चेत् कर्मणः एव षष्ठीविभक्तिः भवति कर्तुः न भवति इति निषेधः अपि अस्ति खलु सत्यं तत्र सत्यं निषेधः अस्ति तर्हि अत्र निषेधः यः अस्ति कर्मणः षष्ठी भवति इति पूर्वसूत्रेण अपि उक्तं तद् अत्र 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 अस्माकम् अवधानं कुत्र भवेत् इति चेत् उभयप्राप्तौ कर्मणि इत्यनेन कर्तुः षष्ठी न भवेत् इति निषेधे एव अस्माकम् अवधानम् अत्र निषेधस्य विधानम् अस्ति तर्हि तादृशनिषेधः कस्य निषेधः इति चेत् वर्तिनं सूत्रस्य एव निषेधः वर्तिनः सूत्रस्य एव निषेधः तर्हि तत् किम् इति चेत् कर्तृकर्मणो कृति इति कृत्वा कर्तृकर्मणो कृति इत्यनेन कर्तुः या षष्ठीविधानं तत्र कर्तुः षष्ठीविधानम् अस्ति खलु कर्तृकर्मणो कृति इति सूत्रेण तस्याः निषेधः तस्य एव निषेधः इति कृत्वा तत्र अनन्तरं यदस्ति अधिकरणवाचिनश्च तस्य विषये प्रसक्तिः नास्ति एतत्तु अनन्तरस्य विधिर्वा प्रतिषेधः वा इति परिभाषायाः आधारेण अस्तु किञ्चित् एकवारं पुनः प्रतिपादयतु अस्तु अत्र एतावता मम मनसि एवम् अस्ति एतावता अस्माभिः परिशीलितेषु उदाहरणेषु सर्वत्र यदा
कर्ता कर्म कर्ता भवति अथवा कर्म भवति तर्हि कर्तृकर्मणो कृति इत्यत्र षष्ठी भवति। यत्र यत्र द्वयमपि अस्ति तत्र एकस्य एव इत्युक्ते कर्मणः एव षष्ठी इति दृष्टम्। अत्र तु द्वयोः अस्ति इति अस्तु। इत्युक्ते नियमसूत्रमिति उक्तं खलु, कर्तृकर्मणो कृति इत्यनेन कर्तुः कर्मणः द्वयोः अपि कृद्योगे षष्ठी भवति इति तावदेव तत्र उक्तं सूत्रे। कर्तुः कर्मणः षष्ठी कृद्योगे इति उक्तम्। उभयप्राप्तिः अस्ति वा एकस्य अस्ति वा इति किमपि न उक्तं। तर्हि तदनन्तरम् उभयप्राप्तिः इति किं वदति इति चेत् एकस्य एव अस्ति चेत् चिन्ता नास्ति, परन्तु उभयत्र प्राप्तिः एकस्मिन्नेव वाक्ये कर्तुः अपि अस्ति कर्मणः अपि अस्ति चेत् तर्हि कर्मणः एव षष्ठीविभक्तिः भवति, कर्तुः न भवति इति निषेधः अस्ति। कर्मणः भवति इति तु पूर्वमेव प्राप्तमस्ति अस्माभिः। अत्र तु अस्माकम् अवधानं कर्तुः षष्ठी न भवति इति निषेधे एव अस्ति। तर्हि निषेधः कस्य निषेधः इति चेत् पूर्वसूत्रस्य निषेधः, न तु अनन्तरस्य। अस्तु अस्तु, तर्हि इदानीम् अस्माकं प्रकृत उदाहरणे किम् अस्ति इति चेत् अत्र इदं तत्र सन्देहः नास्ति। भुक्तम् इत्यत्र इदं भुक्तम् इति स्पष्टः अस्ति। कर्म अस्ति तत्र ओदनशब्दः अपि च एषा इमे इति इदं शब्दः, इदशब्दस्य षष्ठी कथं भवति इत्येव। अत्र कृत् योगे अस्ति इति कृत्वा कर्तृकर्मणो कृति इति सूत्रं प्रथमं प्रवर्तयितुम् आगच्छति। तर्हि तत्र लोकाव्यनिष्ठकलतॄणाम् इति निषेधकसूत्रेण तत्र निषेधः कृतः अस्ति। तु अधिकरणवाचिनश्च इति सूत्रेण षष्टिविधानं भवति। षष्टिविधानं कस्य इति पृष्टे तत्र कर्तुः अपि भवति कर्मणः अपि षष्ठी भवति इति अस्ति स्थितिः। तत् कथम् इति चेत् तत्र उभयप्राप्तौ कर्मणि इति यत् नियमसूत्रमस्ति तत् किं वदति इति चेत् यदि एकस्मिन् वाक्ये कर्ता अपि अस्ति कर्म अपि अस्ति, इत्युक्ते कृत्योगे तत्र कर्ता अपि अस्ति कर्म अपि अस्ति, तर्हि कर्मणः षष्ठी भवति, न कर्तुः षष्ठी न भवति इति उभयप्राप्तौ कर्मणि भवति। तत् कथम् इति चेत् तत्र उभयप्राप्तौ कर्मणि एव षष्ठी इति उक्तं। तर्हि अधिकरणवाचिनश्च इति सूत्रेण कर्मणः एव षष्ठी स्यात्। किमर्थं कर्तुः अपि षष्ठी इति चेत् अधिकरणवाचिनश्च इति सूत्रेण तत्र कर्मणः एव षष्ठी स्यात्, न तु कर्तुः इति चेत् तत्र उभयप्राप्तौ कर्मणि यत् नियमसूत्रमस्ति तत् सूत्रं कर्तृकर्मणो कृति इति अव्यवहितस्य सूत्रं यत् पूर्वसूत्रमस्ति, अव्यवहितस्य सूत्रस्य यत् विधिः अस्ति तस्य एव नियमनम् अथवा निषेधं करोति। इदानीं तु अधिकरणवाचिनश्च इति सूत्रं तु व्यवहितम् अस्ति। व्यवहितसूत्रस्य तस्य प्रवृत्तिः न भवति। इत्युक्ते यद्यपि कर्ता अपि अस्ति कर्म अपि अस्ति, कर्तृकर्मणो उभयप्राप्तौ कर्मणि इत्यनेन तत्र कर्मणः एव षष्ठी स्यात् इति स्थिते तत्र अयं नियमः कदा भवति इति चेत् तत्र कर्तृकर्मणो कृति यत् सूत्रं यदा प्रवर्तते तदा एव भवति, तस्य एव निषेधः अथवा नियमनं करोति। अधिकरणवाचिनश्च इति सूत्रं तु तत्र व्यवहितम् अस्ति इति कृत्वा उभयप्राप्तौ कर्मणि इति सूत्रेण न बाधितं भवति इति कृत्वा प्रायः कर्तृकर्मणो कृति इत्यस्मात् कर्तृकर्मणोः
इति अनुवृत्तिः भवितुमर्हति वा भगिनि अत्र अधिकरणवाचिनश्च कर्तृकर्मणोः षष्ठी इति इत्युक्ते अत्र क्रमः कथम् इति चेत् कर्तृकर्मणो कृति इति सूत्रेण षष्ठी प्राप्ता तदनन्तरं न लोकाव्यनिष्ठाकलसूत्रिणाम् इत्यनेन निषेधः षष्ठीविभक्तेः निषेधः पुनः अधिकरणवाचिनश्च इति विधानं कस्य विधानम् इति चेत् कर्तृकर्मणोः एव इति तथा तत्र तर्हि कर्तृकर्मणोः इत्यस्य अनुवृत्तिः अस्ति वा अत्र अनुवृत्तिः न स्वीकृता अनुवृत्तिः स्वीक्रियते चेत् तत्र स्पष्टं भवति खलु सूत्रेण एव स्पष्टं भवति परिभाषायाः आवश्यकता नास्ति सत्यं यतोहि मध्ये तत्र तस्य किम् अस्ति तेन च पूजायां वा किं मध्ये सूत्रमस्ति तस्य च वर्तमाने इति अस्ति खलु तत्र तु कर्तुः कर्मणः अनयोः अनुवृत्तिः न अपेक्षिता इति कृत्वा तत्र अधिकरणवाचिनश्च इत्यत्रापि अनुवृत्तिः नास्ति अनुवृत्तिः न स्वीक्रियते भगिनी अत्र अधिकरणवाचिनश्च इत्यनेन यस्य कस्यापि षष्ठी न विधीयते खलु केवलम् अत्र कर्तृकर्मणो कृति इत्यनेन एव विधीयते अधिकरणवाचिनश्च इत्यनेन केवलं समासः न भवति न अधिकरणवाचिनश्च इत्यनेनैव षष्ठीविभक्तिः विधीयते कस्य विधीयते पुनर्विधानं कस्य इति चेत् कर्तृकर्मणोः पुनर्विधानं तत्र प्रायः अधिकरणवाचिना च इति सूत्रमस्ति तेन भ्रमः अधिकरणवाचिना च इत्यनेन समासनिषेधः अधिकरणवाचिनश्च इति इदानीं तु विभक्तिविधानस्य चिन्तनमस्ति तत्र समासस्य चिन्तनं नास्ति विभक्तिविधानस्य चिन्तनमस्ति इत्युक्ते यस्य यदि कस्यचित् षष्ठी भवति तदानीमेव अनन्तरं समासः भवति न वा इति चिन्तनम् अत्र कस्य षष्ठी भवति इति चिन्तनं तर्हि अत्र भगिनी यदि उभयप्राप्तौ कर्मणि इत्येव मध्यं विद्यमानं सूत्रम् इति चेत् मध्ये अपवादः पूर्वान् विधीन् एव बाधन्ते न उत्तरान् इति परिभाषया अपि वक्तुं शक्नुमः पूर्वविधिः अस्ति कर्तुम् इदानीं किं सूत्रं स्वीकरणीयमिति एव भ्रमः सम्यक् इति सम्यक् मध्ये अपवादः इत्यपि वक्तुं शक्यते तदेव तत्र अग्रे उक्तमस्ति तत्र कः पठति अग्रिमं सूत्रं निष्ठा इति लिखितमस्ति खलु तत्र लोकव्ययनिष्ठा खलर्थतॄणां तत्र निष्ठा इति क्तप्रत्ययस्य रेप्रेसेण्टेटिव् अस्ति तर्हि तस्य सूत्रस्य निष्ठा इति पदस्य अर्धभागः व्यर्थः जायते वा और अधिकरणे तस्य सूत्रस्य न अर्धभागः व्यर्थः न निष्ठा इत्यस्य सर्वत्र यदि तप्रत्ययः कर्मार्थे विहितः अस्ति तदानीं तु निष्ठा इत्यनेन तत्र कर्तुः तत्र षष्ठीविभक्तिः न भवति इदानीं तत्र किं बालकेन गृहं गतम् इति वाक्यमस्ति खलु तत्र गृहं तत्र गतम् इति तप्रत्ययान्तशब्दः कर्मार्थे अस्ति अतः गृहम् इत्यस्य प्रथमविभक्तिः तर्हि कर्तुः का विभक्तिः कृद्योगे कर्तुः कर्तृकर्मणो कृति इति सूत्रेण कृद्योगे कर्तुः अनुक्तकर्तरि षष्ठीविभक्तिः स्यात् परन्तु निष्ठाकलर्थतॄणाम् इत्यनेन निष्ठाप्रत्यान्तस्य योगे कर्तुः षष्ठीविभक्तिः कर्मणः षष्ठीविभक्तिः न भवति इति कृत्वा तत्र कर्तुः षष्ठी नास्ति परन्तु तत्र कर्तृकरणयोः तृतीया इत्यनेन तृतीयाविभक्तिः जायते यतोहि तत्र उत्सर्गसूत्रं तु कर्तुः करणस्य च तृतीयाविभक्तिः भवति कर्तृकरणयोः तृतीया इति सूत्रेण तृतीयाविभक्तिः भवति तत् प्रबाद्य अत्र षष्ठीविभक्तिः कर्तृकर्मणो कृति इत्यनेन षष्ठीविभक्तिः कर्तुः या तृतीया प्राप्ता तस्य बाधकमस्ति कर्तृकर्मणो कृति इत्यनेन तस्य बाधकमस्ति न लोकाव्यनिष्ठाकलर्थतॄणाम् इत्यनेन परन्तु इदानीं षष्ठी बाधिता च तृतीया भवति अधिकरणस्य विषये एव 2368 अधिकरणस्य अस्ति चेत् तदानीं तु कर्तुः या तृतीया प्राप्ता अस्ति तस्य बाधकमस्ति अधिकरणवाचिनश्च इति पुनः अत्र तृतीया न भवति परन्तु षष्ठी एव भवति इति कर्तृकर्मणोः कृति इति सूत्रेण अधिकरणवाचिनश्च इत्यनेनैव कर्तृकर्मणो कृति इत्यनेन न अधिकरणवाचिनश्च इत्यनेन
इत्युक्ते अत्र अस्माकं प्रसङ्गः कः इति आदौ अवगन्तव्यं प्रसङ्गः कः इति अवगच्छामः चेत् अत्र प्रसङ्गः कर्तुः कर्मणोः अनयोः षष्ठी इति प्रसङ्गः ततः आरब्धः अस्ति अस्माकं तत्र किं सूत्राणि कर्तुः कर्मणः षष्ठी भवति इति आरब्ध इति सूत्रम् आरब्धं तर्हि तस्य विषये एव निषेधः अस्ति तस्य विषये एव अपवादः अस्ति तत्र मध्ये नियमनं कृतमस्ति तादृशनियमनं केवलं पूर्वस्य सूत्रस्य विषये एव अनन्तरं यानि सूत्राणि सन्ति तेषां विषये तादृशनियमनं नास्ति तदर्थं तत्र मध्ये अपवादः पठितः अस्ति अथवा तत्र यः प्रतिषेधः अस्ति कर्तुः न भवति इति प्रतिषेधः सः प्रतिषेधः केवलं पूर्वस्य विषये एव न तु अनन्तरस्य विषये इति कृत्वा तत्र उभयप्राप्तौ इति सूत्रमेव नास्ति इति चिन्तयतु अत्र अधिकरणवाचिनश्च अनन्तरं तस्य च वर्तमाने इत्यत्र सर्वत्र उभयप्राप्तौ कर्मणि इति सूत्रमेव नास्ति इति वयं चिन्तयामः चेत् स्पष्टतया अवगम्यते तत्र कर्तृकर्मणो कृति न लोकाव्ये निष्ठा कलत्रतॄणाम् इत्यनेन निषेधः पुनः अधिकरणवाचिनश्च इत्यनेन पुनर्विधानं कस्य विधानम् इति चेत् यस्य विधानं पूर्वम् आसीत् तस्य एव खलु तस्य अस्ति ध्वनिः द्वयमपि कर्तृः अपि च कर्मणोः षष्ठी भवति कर्तृकर्मणोः कृति इत्यनेन अधिकरणवाचिनश्च इति सूत्रस्य निषेधः केवलम् उभयप्राप्तौ कर्मणि इत्यस्य कृते एव न अधिकरणवाचिनश्च इति निषेधः उभयप्राप्तौ इति न उभयप्राप्तौ कर्मणि इत्यत्र यः निषेधः अस्ति कर्तुः न भवति इति निषेधः सः निषेधः केवलं कर्तृकर्मणो कृति इति सूत्रस्य विषये एव अस्ति तस्य प्रसक्तिः परन्तु अधिकरणवाचिनश्च इत्यस्य कृते नास्ति अतः अधिकरणवाचिनश्च इत्यत्र उभयप्राप्तिः अस्ति चेदपि वि विल् डिफाल्ट् टु द मूलसूत्रम् इति कर्तृकर्मणो कृति कर्तृकर्मणो कृति इत्यनेनैव प्रथमतया आदौ विधानम् आसीत् खलु मध्ये तत्र नियमनं कृतं तस्य नियमनस्य चिन्तनम् अत्र नास्ति अधिकरणवाचिनश्च इति सूत्रस्य विषये नास्ति इति कृत्वा आदौ तु मूलतः कर्तुः कर्मणोः षष्ठी इति मूलविधानम् अस्ति उत्सर्गविधानं तस्य तस्य निषेधकसूत्रमस्ति न लोकाव्ये निष्ठाकलत्रणाम् इति निषेधः अस्ति पुनः तस्य विधानं किम् इति चेत् अधिकरणवाचिनश्च इत्यनेन विधानं तर्हि कस्य विधानम् इति चेत् उत्सर्गरूपेण यस्य विधानम् आसीत् तस्य एव विधानमत्र कर्तुः कर्मः द्वयमपि षष्ठीविभक्त्याम् आगच्छति कार्यम् अधिकरणवाचिनश्च इति सूत्रेण भवति वा कर्तृकर्मणोः कृति इति अस्मिन् प्रसङ्गे अधिकरणवाचिनश्च इति सूत्रेण एव भवति परन्तु कस्य प्रसङ्गे इति चेत् कर्तृकर्मणो कृति इत्यस्य प्रसङ्गे तदेव उत्सर्गसूत्रमस्ति खलु तस्य विषये एव अत्र वदन् अस्ति अतः अत्र विधिसूत्रं प्रतिप्रसव इति वक्तुं शक्यते वा निषेधस्य निषेधः इति प्रतिप्रसवः एव विजयलक्ष्मी भगिनी किम् उक्तवती अस्मिन् प्रसङ्गे अधिकरण यत्र उक्तमस्ति 2368 एव विधिसूत्रं खलु विधिसूत्रम् अस्तु न तु 2365 कुत्र अस्ति 2365 मया न स्थापितं कर्तृकर्मणोः कृति इति विधिसूत्रं नास्ति न विधिसूत्रमेव तदपि विधिसूत्रं तदेव उत्सर्गसूत्रमस्ति आदौ तत्र प्रसङ्गः अस्ति कृद्योगे षष्ठी भवति इति तत्र एव आरब्धमासीत् कर्तुः कर्मणोः अस्मिन् प्रसङ्गे कार्यं तु अस्मिन् अधिकरणवाचिनश्च इति सूत्रेण एव भवति खलु अधिकरणवाचिनश्च इति सूत्रेण एव भवति परन्तु अत्र कर्तुः कर्मणः इति अनुवृत्तिः नास्ति इति कृत्वा अस्माकं संशयः कस्य षष्ठीविभक्तिः इति संशयः तदानीं तत्र वयं वदामः अत्र प्रकरणं किम् अत्र प्रकरणं तु कर्तुः कर्मणोः षष्ठी इति एव प्रकरणमस्ति तर्हि तादृशप्रकरणस्य प्रसङ्गः अत्रापि अस्ति प्रसङ्गप्राप्तम् अस्माकं प्रश्नः किं कः प्रश्नः आसीत् इति चेत् अत्र किं कस्य प्रसङ्गः अस्ति उभयप्राप्तौ कर्मणि इत्यस्य प्रसङ्गः अस्ति वा कर्तृकर्मणो कृति इत्यस्य प्रसङ्गः अस्ति वा इति चेत् अस्माभिः इदानीं ज्ञातुम् उभयप्राप्तौ कर्मणि इत्यस्य प्रसङ्गः केवलं कर्तृकर्मणो कृति इति विषये एव अस्ति अन्येषां सूत्राणां विषये नास्ति इति कृत्वा तत् सूत्रमेव इदानीं त्यजामः अस्माकं चिन्तनक्रमे तर्हि साक्षात् कर्तृकर्मणो कृति इति सूत्रमस्ति तस्य अनन्तरम् अधिकरणवाचिनश्च इति सूत्रमस्ति अनन्तरं न लोकाव्ये निष्ठाकलत्रतॄणाम् इति सूत्रमस्ति तर्हि आदौ कर्तृकर्मणो कृति इति सूत्रेण षष्ठीविभक्तिविधानं कर्तुः कर्मणोः तदनन्तरं न लोकाव्ये निष्ठाकलत्रतॄणाम् इत्यनेन निषेधः यदा निषेधः भवति तत्र तु केवलं
यदि तप्रत्ययः कर्मार्थे अस्ति तर्हि कर्तुः एव निषेधः कर्तुः षष्ठी न भवति इत्येव निषेधः तत्र इष्टा इत्यत्र न लोकाव्यनिष्ठा कलसूत्रिणाम् इत्यत्र कर्तुः षष्ठी न भवति इति निषेधः एवम् अत्र तप्रत्ययः कर्त्रार्थे अस्ति तदानीं कर्मणः षष्ठी न भवति इत्यपि निषेधः तत्र न लोकाव्यनिष्ठा कलसूत्रिणाम् इत्यत्र यदि प्रत्ययः भावार्थे अस्ति तर्हि किमपि न उक्तं तर्हि कर्तुः षष्ठी न भवति इति अपि अस्ति अत्र निष्ठा न लोकाव्यनिष्ठा कलसूत्रिणाम् अतः कर्तरि एव भवतु कर्मणि एव भवतु अथवा भावे एव भवतु सर्वत्र निष्ठा इत्यनेन निषेधः अस्ति अधिकरणार्थे भवति चेदपि तत्र निष्ठा इत्यनेन निषेधः अस्ति यतोहि कर्ता कर्म अनुक्तः अस्ति इति कृत्वा तत्र निषेधः अस्ति परन्तु तदानीं तत्र अधिकरणवाचिनश्च इति सूत्रम् आगत्य वदति तत्र षष्ठीविधानम् अस्ति इति वदति तर्हि कस्य विषये इति चेत् तप्रत्ययः कृत् प्रत्ययः अस्ति अतः कृत् प्रत्ययस्य प्रसङ्गः अस्ति कृत् प्रत्यये कर्तुकर्मणोः षष्ठी भवति इति प्रसङ्गः अस्ति इति कृत्वा अत्रापि तस्य एव प्रसङ्गः भगिनी तर्हि अन्ततो गत्वा द्वयोः परिभाषयोः यद्यपि किमपि स्वीकर्तुं शक्नुमः तत्र अन्ततो गत्वा तत्र कर्तुः कर्मणषष्ठी प्राप्नुमः किल तत्र अनन्तरस्य विपरीवा प्रतिषेधो वा न मध्ये अपवादः पूर्वविधिं बाधन्ते नात्र इति अपि स्वीकर्तुमपि शक्नुमः एतदपि स्वीकर्तुं पूर्वमपि स्वीकर्तुं शक्नुमः सत्यं सत्यं आम् अत्र काशिकाकारः द्वयमपि परिभाषाद्वयमपि काशिकाकारेण दत्तं बालमनोरमाकारः तु केवलम् एकमेव वदति तत्र परन्तु अस्माकं सुलभतया अवगमनार्थं मध्ये अपवादाः पूर्वं विधिं बाधन्ते न इति तु स्पष्टमस्ति बहु स्पष्टमस्ति परन्तु स्वीकरोतु अस्तु यतोहि अनन्तरस्य विधिर्वा प्रतिषेधः वा इति किञ्चित् जटिलमस्ति तत्र कुत्र भवति इति किञ्चित् अवगमने क्लेशः भवति परन्तु मध्ये अपवादः इति स्वीकरोतु तर्हि चिन्ता नास्ति बालमनोरमे तदपि उक्तं खलु अतः तदपि स्वीकरोतु नास्ति चिन्ता यद् सौलभ्यमस्ति तत् स्वीकरोतु भगिनी न लोकाव्ययनिष्ठा कलर्थतॄणाम् अग्रिमं सूत्रमस्ति तस्य मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नो उत्तरान् इति उक्त्वा अधिकरणवाचिनश्च इति सूत्रमपि कार्यं न करोति इति वक्तुं शक्यते खलु तर्हि अधिकरणवाचिनश्च इति सूत्रं किमर्थं कृतम् इति प्रतिपादयतु एतत्तु जलेबि इत्युक्ते अत्र कथं चिन्तनीयम् इति चेत् अधिकरणवाचिनश्च इति सूत्रं प्रतिप्रसवरूपेण एव कृतं खलु यः निषेधः प्राप्तः अस्ति न लोकाव्यनिष्ठा कलसूत्रिणाम् इति निषेधः प्राप्तः अस्ति सर्वत्र निषेधः प्राप्तः अस्ति तस्य प्रतिप्रसवः अधिकरणवाचिनश्च इति सूत्रेण भवति इति कृत्वा अधिकरणवाचिनश्च इति अपवादसूत्रमस्ति न लोकाव्यनिष्ठा कलसूत्रिणाम् इति सूत्रस्य अत्र पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्यस्य प्रसङ्गः अस्ति न तु मध्ये अपवादः इत्यस्य कुत्र भगिनि तत्र अधिकरणवाचिनश्च न लोकाव्यनिष्ठा कलसूत्रिणाम् पुरस्ताद् अपवादः पूर्वमस्ति अनन्तरान् विधीन् बाधते अतः तत्र अधिकरणवाचिनश्च एव तत्र जयं प्राप्नोति अन्ततो गत्वा इति एव अस्तु तर्हि अत्र स्थगनं कुर्मः किञ्चित् चिन्तनं कुर्वन्तु समयः अतीतः अस्तु वस्तुतः अत्र पुनस्मरणम् अस्ति न तु प्रथमवारपठनम् इति स्मर्तव्यम् मम तु प्रथमवारपठनं भवत्याः अस्ति आं समीचीनम् अस्तु तर्हि अत्र स्थगनं कुर्मः धन्यवादः धन्यवादः